सर्वेभ्यः मम नाम प्रियांशु मिश्रा। शिक्षाशास्त्रस्य प्रथमवर्षीयछात्रोऽहम् एवं च मम अनुक्रमाङ्कः अस्ति 22। अद्य मम विषयः अस्ति भोजपुरी भाषया सह संस्कृतभाषायाः सम्बन्धः। तत्र सर्वप्रथमं प्रस्तावना अस्ति भारतीयभाषापरम्परा अत्यन्तं प्राचीनं बहुशाखां विस्तीर्णं क्षेत्रमस्ति। अस्मिन् विस्तीर्णभारतीयभाषासंसारे संस्कृतभाषा अद्यापि मूलभूतं प्रेरकं केन्द्रीयं च स्थानं धारयति। संस्कृतभाषा केवलं वैदिकानां ग्रन्थानां भाषा न, अपि तु समग्रस्य भारतीयसंस्कृतेः काव्यपरम्परायाः तत्त्वचिन्तनस्य तथा साहित्यमञ्जूषायाः मूर्तिः एव। तस्यैव संस्कृतमूलायाः धारायाः प्रवाहेण भारतस्य उत्तरप्रदेश, बिहार, नेपाल आदिषु क्षेत्रेषु प्रचलिता एका भोजपुरी भाषा उद्भवम् आप्नोति। भोजपुरी भाषा इति नाम विख्याता भाषा इदानीं जनसामान्यसंवादभाषारूपेण विशेषप्रसिद्धा, किन्तु तस्याः जडशाखा बीजाः संस्कृतभाषायाम् एव प्रतिष्ठिताः। अतः एतत् लेखे संस्कृतभोजपुरीयोः परस्परसम्बन्धः ध्वन्यात्मकः, शब्दकोशीयः, व्याकरणीय, ऐतिहासिकः, साहित्यिकश्च सम्बन्धः विस्तारतया विवेच्यते। सर्वप्रथमं वयं द्रष्टुं शक्नुमः ऐतिहासिकपरिप्रेक्ष्यः। भारतीयभाषायाः सामान्यतया आर्यभाषावर्गे अन्तर्भवति। आर्यभाषा द्विधा, वैदिकी यथा प्राचीनसंस्कृतम् एवं च लौकिकी पाणिनीयसंस्कृतम्। एतेभ्यः समयक्रमेण प्राकृत अपभ्रंशादयः प्रादुर्भूताः। भोजपुरी भाषायाः विकासः निम्नलिखितरूपेण निरूपयितुं शक्यते। वैदिकसंस्कृतं, तदनन्तरं संस्कृतं, तदनन्तरं प्राकृतं, तदनन्तरम् अपभ्रंशः, तदनन्तरं पूर्वबोलीभेदाः। एतत् भोजपुरी भाषा पूर्वबोलीभेदस्य अन्तर्गते आगच्छति। भोजपुरी भाषायाः उद्भवः, विकासश्च। भोजपुरी भाषा भारतीयसंस्कृते विशेषस्थानं धारयति। सा आर्यभाषासमूहस्य एकस्मिन् प्रमुखम् उपभेदम् अन्तर्भवति। वैज्ञानिकदृष्ट्या भोजपुरी भारतीया अपभ्रंशभाषायाः प्राकृतभाषायाश्च परम्परायां विकसिता अस्ति। प्राचीनकाले शौरसेनीप्राकृतं, मागधीप्राकृतं च उत्तरपूर्वभारते यथावत् प्रचलितम्। तयोः भाषयोः ध्वन्यात्मक-व्याकरणात्मकभेदाः अभवन्। एतेभ्यः अपभ्रंशरूपेभ्यः एव आधुनिकभारतीयाः जनभाषाः, विशेषतया भोजपुरी, मैथिली, मगही इत्यादयः उद्भूताः। भोजपुरी भाषा सरलसौष्ठवयुक्ता, मधुरस्वरभारिता च अस्ति। तथा तस्याः शब्दसम्पदः संस्कृत, प्राकृत, मागधी परम्परायाः आन्तरिकत्वं प्रकटयति। अद्यापि अस्याः भाषायाः मूलरूपे प्राचीनसंस्कृतधातूनां तद्धितप्रत्ययानाम् उपसर्गाञ्च प्रभावः स्पष्टतया दृश्यते। अतएव भोजपुर्याः उद्भवः नितान्तं परम्परानुगतः, समृद्धश्च इति निष्कर्षः भवति। भोजपुरी भाषायाः विकासः। भोजपुरी भाषा भारतस्य पूर्वभागे, विशेषतः बिहारप्रदेशे, उत्तरप्रदेशस्य पूर्वाञ्चले, झारखण्डप्रदेशस्य कतिपयभागेषु च प्रचलिता एका महत्त्वपूर्णा आर्यभाषापरिवारस्य उपभाषा अस्ति। अस्याः भाषायाः मूलं संस्कृतभाषायां प्रतिष्ठितमस्ति इति मतं विद्वांसः अनुमन्यन्ते। काले काले अस्याः भाषायाः रूपविकासः, ध्वन्यात्मकपरिवर्तनं, शब्दसमृद्धिश्च व्याकरणीयपरिवर्तनानि च द्रष्टुं शक्यन्ते। प्राचीनकाले अयं प्रदेशः मगध, कौशल, विहेदादिभिः संस्कृतेः केन्द्रभूतः आसीत्। तस्मात् भोजपुरी भाषायाः प्रभावः संस्कृतभाषया सह अत्यन्तं दरीदृश्यते। कालान्तरं प्राकृत अपभ्रंशरूपाणां विकासेन सह भोजपुरी भाषा अपि स्वीयं नूतनं रूपं प्राप। भोजपुरी भाषायाः क्षेत्रम्। भोजपुरी भाषा इण्डो आर्यभाषायाः एकः प्रमुखभागः अस्ति, यस्य मूलभूतं क्षेत्रं भारते देशे बिहारस्य पश्चिमभागे, विशिष्टतया पुरातन शाहाबाद, उत्तरप्रदेशस्य पूर्वीभागे, पूर्वाञ्चले यथा मिर्जापुर, वाराणसी एवं च आजमगढ़ इत्यादिषु क्षेत्रेषु
एवं च झारखण्डप्रान्तस्य उत्तरोत्तरभागे च अस्ति। अपरे द्वितीयकार्यकालात् एषा भाषा नेपालस्य तराईक्षेत्रे मध्येश लुम्बिनी प्रदेशेषु अपि प्राकृतरूपेण भाषिता अस्ति। अस्याः भाषायाः वक्तारः वयं पश्यामश्चेत् संख्यात्मकदृष्ट्या वयं पश्यामश्चेत् भारतसर्कारस्य जनगणनानुसारं भोजपुरी भाषायाः वक्तारः उपसमीपं वैश्विकस्तरे 50 मिलियन अर्थात 50 दशलक्ष एवं अतिरिक्तः अन्य वक्तारः यः हिंदी एवं च अंतर्गताः गणिताः सन्ति तेष्वपि बहवः भोजपुरी भाषाम् उपयोग्यन्ते। भोजपुरी भाषायाः साहित्य समृद्धि। भोजपुरी भाषा भारते अत्यन्तं प्राचीनानां लोकभाषासु प्रमुखा वर्तते। अस्याः भाषायाः मूलं प्राकृत अपभ्रंश परम्परायां दृश्यते। समयानुसारं भोजपुर प्रदेशस्य जनजीवनं संस्कृतिः चिरपरम्परा च अस्याः भाषायाः साहित्ये स्पष्टतया प्रतिफलति। भोजपुरी भाषायाः साहित्य समृद्धिः अद्यतनकाले अत्यन्त प्रमुख्याता अस्ति। यतो हि तत्र लोकगीतानि कथा साहित्यं नाटकानि काव्यानि आधुनिकसाहित्यं च बहुविधरूपेण विकसितानि सन्ति। लोकसाहित्यं भोजपुरी साहित्यस्य प्राणरूपेण स्थितं। कजरी सोहर बिरहा कहखा होलीगीतादयः सन्ति। लोकगीतप्रकाराः ग्रामजीवनस्य भावनाः उत्सवप्रकृतिः सामाजिकं व्यवस्था च प्रतिबिम्बयति। लोककथाः दन्तकथाः उपाख्यानि च जनमानसस्य आदर्शान् मूल्यप्रणालिकां सांस्कृतिकविश्वासं च प्रकटयन्ति। भोजपुरी भाषायाः संस्कृतभाषया सह सम्बद्धः। प्रथममस्ति ध्वन्यात्मकसम्बन्धः। भोजपुरी भाषायाः उच्चारणपद्धतिः संस्कृतध्वनिसंरचनायाः सन्निकर्षं दर्शयति। यथा वर्णानाम् उच्चारे स्पष्टता, दीर्घ-ह्रस्व-भेदः, घोष अघोष वर्णानां प्रयोगः, अनुनासिकत्वस्य प्राकृतप्रयोगः। द्वितीयम् अस्ति रूपरचनात्मकसम्बन्धः। भोजपुर्याम् उपपदविभक्त्याः अवशेषाः संस्कृतव्याकरणस्य प्रत्यक्षसङ्केताः भवन्ति। उदाहरणरूपेण वयं पश्यामश्चेत् हमरा, तुहरा, उकरा इत्यादीनि रूपाणि संस्कृतस्य अस्य तस्य अमुष्य इत्यादि रूपाणां लोकभाषीयपरिवर्तनम्। एवं च अन्यानि उदाहरणानि अपि सन्ति। यथा चल, खा, पा इत्यादीनि धातुरूपाणि लोट्लकारस्य स्वरूपं द्योतयन्ति। तृतीयमस्ति शब्दसम्बन्धः। भोजपुरी भाषायां संस्कृतभाषायाः उद्भूताः शब्दाः सहसः दृश्यन्ते। उदाहरणरूपेण वयं पश्यामश्चेत् अग्नि, भोजपुर्यां वयं वदामः अग्नि, परन्तु संस्कृत इति भाषया अग्नि भवति। एवं च नयन, संस्कृतेन नयनं। कान वयं संस्कृतभाषया वच्मः कर्णः। एवं च गाछ, संस्कृतभाषायां वयं वदामः वृक्षः। एवं च भोजपुर्यां वयं वदामः दूध, परञ्च संस्कृते वयं वदामः दुग्धः। भोजपुरी भाषायां लोकोक्तयः, मुहावरा अर्थात् उदाहरणरूपेण वयं पश्यामश्चेत् एका मुहावरा अस्ति भोजपुर्यां, खोपड़ी गरम होगी बका। तो संस्कृते इत्यस्य अर्थः भवति अथवा हिंदी भाषायां बहुत गुस्सा आना, अत्यधिकक्रोधः यदा आगच्छति। द्वितीयम् अस्ति एकं लोकोक्तयः अस्ति भोजपुरी भाषायां बापे पूत परापत घोड़ा, कुछ नाता थोड़ा थोड़ा। अर्थात पिता पुत्रस्य सम्बन्धः अत्र दृश्यते। अर्थात यः पुत्रः अस्ति सः तस्मिन् मध्ये तस्य पितुः किञ्चित् गुणानि अवश्यमेव आगच्छतानि। एवं च तृतीयमस्ति घोंघा बन के बैठल बा। अर्थात यह कोऽपि व्यक्ति अस्ति सः बहु
आलस्ययुक्तः अस्ति। तेषु अर्थेषु एतत् यत् शब्दाः अर्थात् मुहावराः सन्ति ते अपि प्रयुक्तानि सन्ति।